हरि ओम्। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतम्। वयं श्री अरविन्दस्य दि मदर् इति आङ्ग्लस्य संस्कृत अनुवादं पश्यन्तः स्मः। वयम् एतावता साधकस्य विषये वयं ज्ञातुं प्रयत्नं कुर्वन्तः स्मः। आध्यात्मिकमार्गे दिव्यमातुः मार्गे यदि अग्रे गन्तव्यं चेत् साधकः भवितव्यं चेत् कथं भवेत्, कीदृशः भवेत्, कथं चिन्तनीयम् इत्यादिकं पश्यन्तः स्मः। पूर्वं केवलम् अस्माकं कार्यस्य प्रतिफलं श्रीमातुः आनन्दः एव इति एव, तदेव अस्माकं पारितोषिकं, तदेव अस्माकं प्रतिफलम् इति चिन्तयन्तः अग्रे गन्तव्यम् इति उक्तवन्तः। सा स्थितिः कदा भवति, कथं भवति इत्यादिकमपि किञ्चित् अग्रे वदन्नस्ति, पश्यामः। परम् आयास्यति स समयः यदा एषा अनुभूतिः अधिकाधिकं भविष्यति यत् भवन्तः यन्त्राणि न परन्तु भवन्तः कर्मिणः। ओके, इत्युक्ते अत्र यूयं यन्त्राणि न तु कर्मिणः इति। अत्र वयं साधकाः न, वयं परिकरमेव, तत्र देव्याः हस्ते उपकरणमेव इति चिन्तनीयम् इति। यतोहि पूर्वम् अनन्यभक्तिबलेन भगवत्या श्रीमात्रा सह भवतां सम्बन्धः तथा घनिष्ठः भविष्यति यथा कस्मिन्नपि काले केवलम् एकाग्रीभूय सकलमपि तद्हस्तयोः समर्पयन्तः भवन्तः तत्क्षणं तस्याः सद्यः मार्गनिर्देशं प्रत्यक्षम् आदेशं प्रेरणां वा प्राप्स्यन्ति। किञ्च कर्तव्यकर्मणः तस्य सम्पादनस्य तत्फलस्य च स्पष्टसङ्केतमपि आसादयिष्यन्ति। तत्र भवन्तः प्राप्नुवन्ति इति वदति। सुन्दरम् अत्र उल्लेखनम् अस्ति। तत्र तत् सर्वमपि तया एव क्रियते इति अनुभूतिः अस्माकं मन्दम् आगच्छति। ततश्च भवन्तः अनुभविष्यन्ति यत् भागवतशक्तिः न केवलं भवतां कार्याणि प्रेरयति प्रचालयति च, परन्तु प्रवर्तयति सम्पादयति च। केवलं प्रेरणं न, तस्य पालनमपि करोति इति। भवतां सर्वाः अपि क्रियाः तस्याः एव उद्भवन्ति। भवतां सर्वाः अपि शक्तयः तस्याः एव। भवतां देह प्राण मनः इति सर्वमपि तदीयकार्यस्य सचेतन सानन्द यन्त्राणि, तदीय लीला साधनानि स्थूल जगति तद् अभिव्यक्तये संचकरूपाणि। अस्मात् ऐक्यात् अवलम्बात् च अन्या सुखतर अवस्था नैव सम्भवति। तत्र पश्यन्तु, तत्र सम्यक् वदति, इतोपि सुखं किमपि नास्ति। यदि सर्वं सा एव अस्मासु सूचयन्ति कारयन्ति अस्ति, तत् अभिज्ञाय वयं यदि अनुसरामः तर्हि अत्यन्तं सुखं वयम् अनुभवामः। यतोहि अस्मिन् पदन्यासः अज्ञानगत संघर्षमय क्लेश संकुल
जीवनस्य सीमारेखायाः परतः युष्माकं भवताम् आध्यात्मसत्तायाः सत्यं तस्याः गभीरशान्तिं प्रगाढानन्दं च प्रापयति। पश्यन्तु, इत्युक्ते अज्ञानगत सङ्घर्षमय जीवनस्य चिन्तनं, तत्र परतर उद्वेगः इत्यादिकं किमपि न भवति। यदि सा स्वीकरोति तर्हि अस्माकं चालनम् इति प्रगाढ आनन्दं वयम् अनुभवामः। यदा इदं रूपान्तरं प्रवर्तते तदा भवन्तः अहङ्कारस्य समस्त विकृति दोषेभ्यः आत्मानं मुक्तं रक्षन्तु इति रक्षणीयम् इति अपि विशेषेण अवधातव्यम्। अत्र इतोपि अस्माभिः किं करणीयम् इति वदन्ति। अस्यां तत्र स्थितौ अपि तत्र अहङ्कारः तत्र प्रवेष्टुं शक्नोति, तस्य जागरूकता करणीया अस्ति। कापि अभियाचना आग्रहपरता वा भवताम् आत्मदानस्य आत्म उत्सर्गस्य च निर्मलतां कलङ्कयितुं युष्मासु अलक्षितं न प्रविशेत्। तत्र तदेव सर्वदा जागरूकता भवितव्यं। तत्र अस्मासु एते तत्र प्रमादवशात् वा न प्रविशेयुः, तदा अस्माभिः रक्षणीयम्। न स्यात् कापि आसक्तिः कर्मणि तत्फले वा, न स्यात् कोऽपि पणबन्धः, न स्यात् कापि अभ्यर्थना तां शक्तिम् अधिकर्तुं या तत्र भवतः अधिकुर्यात् न स्यात् यन्त्रभावस्य गर्वः, तत्र वृथा अभिमानः दर्पः वा। कदाचित् अहं भगवतः उपकरणम् इत्यपि अस्माकं गर्वः अहङ्कारः भवितुम् अर्हति, तदपि न भवेत् इति वदन्ति। न एतत् सहनीयं भवद्भिः यत् भवतां मनसि प्राणे वा शरीरस्य अङ्गेषु वा विद्यमानं किमपि भवतु, भवत्सु क्रियारतानां शक्तीनां महतां विकृत्य स्वकार्यार्थं व्यवहरेत् अथवा तां स्वकीय पृथक् व्यक्तिगततुष्टये अधिकुर्यात्। अत्र एतेषां विषये किमपि अस्माकं व्यक्तिगत आनन्दस्य कृते न उपयोक्तव्यम् एव इति वदन्ति। भवतां श्रद्धा, सत्यनिष्ठा, अभीप्सायाः शुद्धता चरमा परमा च स्यात्। तदत्यन्त सुप्रीम भवेत्। किम् अस्माकं श्रद्धा, सत्यनिष्ठा टु सिन्सियरिटी, अभीप्सा एस्पिरेशन perfection, aspirations perfection, अभीप्सायाः शुद्धता। तथा सति प्रत्येकं विक्षोभकारी तत्वं विकृतिजनक प्रभावश्च भवतां प्रकृतेः क्रमशः अपगमिष्यति। एवं यदि भवति अस्माकं तत्र प्रकृतेः, अस्माकं नेचर्, अस्माकं स्वभावस्य एव एतादृश विकृतयः न भवन्ति इति वदति। अवगच्छामः, आचरामः। स्वस्ति।